नमः श्रीयतिराजाय विवेकानन्दसूरये सच्चित्सुखस्वरूपाय स्वामिने तापहारिणे स्वामिने तापहारिणे। सा मे वाग्देवता निवसतु वदने सर्वदा सुप्रसन्ना। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्ताम् श्रूयते वा? हरि ओम्। आं श्रूयते। योऽन्तः प्रविश्य मम वाचमिमां प्रसुप्तां सञ्जीवयत्यखिलशक्तिधरस्वधाम्ना अन्यांश्च हस्तचरणश्रवणत्वगादीन् प्राणान् नमो भगवते पुरुषाय तुभ्यम्। अजामेकां लोहितशुक्लकृष्णां बहुविप्रजासृजमानां नमामः। अजायेतां जुषमाणां भजन्ते जहत्येनां भुक्तभोगान् नुमस्तान्। कपिलाय नमस्तस्मै येनाविद्यो दधौ जगतिमग्ने कारुण्यात् सांख्यमयी नौरिव विहिता प्रतरणाय। सनकश्च सनन्दश्च तृतीयश्च सनातनः कपिलश्चासुरिश्चैव वोढुः पञ्चशिखस्तथा सप्तैते ब्रह्मणः पुत्राः सप्त प्रोक्ता महर्षयः। कपिलाय महामुनये मुनये शिष्याय तस्य चासुरये पंचशिखाय तथेश्वर कृष्णाय इते नमस्यामः। ओम नमः कपिलादिभ्यः सांख्य संप्रदाय कर्तृभ्य ऋषिभ्यो नमो महद्भ्यो गुरुभ्यः। दुःखत्रयाभिघाता जिज्ञासा तदपघातके हेतौ दृष्टे सा पार्था चेन्नैकान्तात्यन्ततो भावा। एतावता सांख्य कारिकायाम् अस्माभिः केचिद् विषयाः आलोचिताः सन्ति। तत्रापि अंतःकरणं बहिःकरणं बाह्यं करणम् इति विषये विस्तृतम् आलोचनं गतदिने अस्माभिः उपस्थापितम्। विशेषतः अंतःकरणस्य बुद्धि अहंकार मनसः बुद्ध्यहंकार मनसां मध्ये कस्य प्राधान्यं, यौगपद्यं क्रमिकत्वं तेषां प्रवृत्तौ, तेषां परस्पराकूत हेतुका वृत्तिः, तत्रापि त्रयोदश विधं करणं, त्रयोदश विधस्य करणस्य भिन्न भिन्न कार्याणि, ततः कर्मणामपि अथवा विषयाणामपि प्रत्येकं दशधा विभागः, आहार्यस्य दशधा, धार्यस्य दशधा, प्रकाश्यस्य दशधा विभाजनम्। अंतःकरणस्य त्रैविध्यं, तत्र साम्प्रतकालं बाह्यं,
त्रिकालम अभ्यंतरम करणम भवति इति प्रतिपादितम। तत्प्रसंगे कालस्य कीदृशं स्वरूपं सांख्याचार्यैः अंगीक्रियते तदपि विचारितम्। यतः सांख्याचार्याणां मते पृथक् कालः नाम किंचित् तत्त्वं न स्वीकरणीयम्। वस्तु यैः वस्तुभिः कालस्य उपाधिः क्रियते, उपाधानं क्रियते, कालस्य खण्डनं क्रियते, तेषां वस्तूनामेव उपयोगेन तैः वस्तुभिरेव अतीत अनागत वर्तमानादि व्यवहारः संभवति। अतः तदेव कालः, तस्य कस्यचित् वस्तुनः वृत्तित्वमेव वस्तुतः कालः भवति, उपस्थितिरेव कालः। अनन्तरं पंच ज्ञानेन्द्रियाणां पंच विषयाः उक्ताः। तत्र पंचानां ज्ञानेन्द्रियाणां रूपरस गंध शब्द स्पर्शाः पंच विषयाः विशेषाः अविशेषाश्च इति उक्तम्। विशेषाः इत्युक्ते स्थूलाः, अविशेषाः सूक्ष्माः। स्थूलभूतानि सर्वदा संकीर्णानि भवन्ति। सुख दुःख मोह रूप संकरः तत्र वर्तते। अविशेषाणां तन्मात्र रूपाणां सूक्ष्माणां तु सत्व प्रधानतया रजस्तमसोः अभिभूतत्वात् सुखात्मकत्वमेव भवति। अतः तानि अविशेषाणि तन्मात्र रूपाणि शब्दादीनि ऊर्ध्व स्रोतसाम इंद्रियैरेव ग्राह्याणि भवन्ति। ये ऊर्ध्व स्रोतसः भवन्ति तेषामेव इंद्रियाणि एतान् विषयान् ग्रहीतुं समर्थानि भवन्ति सुख केवल सुखात्मकत्वात्। विशेष विषयास्तु स्थूल शब्दादयः मनुष्याणां तिर्यग्योनिनां च इंद्रियैः ग्राह्याणि भवन्ति। कर्मेन्द्रियेषु अपि सर्वमपि कर्मेन्द्रियं पंच विषयं पंच अपि विषयान् संकीर्णतया गृह्णन्ति। हस्तः घटं गृह्णाति, सः घटः पांचभौतिकः भवति। रसनेन ओदनः भुज्यते, ओदनस्य रसः गृह्यते, सः ओदनः अपि पांचभौतिक एव। पद्भ्यां चल्यते, तत्र या भूमिः वर्तते सापि पांचभौतिकी एव। मलादिकमपि पांचभौतिकमस्ति। आनन्दः यः गृह्यते सोऽपि पंचभूतेन संकीर्णः एव भवति, पंचभूतैः संकीर्ण एव भवति। केवलं वाक् या वर्तते सा वाक् एक विषया भवति, तत्र केवलं शब्दः विषयः। अतः वाचा शब्दस्यैव निस्सरणम् उच्चारणं क्रियते ध्वनिरूपत्वात्। तस्य पुनः पांचभौतिकत्वं नास्ति, शब्द विषया वाक्।
एतदुक्त्वा अग्रे शान्तकरणा बुद्धिः सर्वं विषयम् अवगाहते यस्मात् इति कारिकायां मनोहंकार सहिता बुद्धिः सर्वमपि विषयम् अवगाहते इति कृत्वा एतद् यत् त्रिविधम् अन्तःकरणमस्ति तत् बाह्यकरणापेक्षया प्रधानं भवति इत्युक्तं तत्र अन्तःकरणं द्वारि बाह्यकरणानि द्वाराणि बाह्यकरणैः एव विषयाणां ग्रहणं वा उपभोगो वा संभवति। एवं त्रिविध अंतःकरणे बुद्धिः प्रधाना भवति। तत्र उच्यते प्रदीपकल्पाः परस्परविलक्षणा गुणविशेषाः कृत्स्नं पुरुषस्य अर्थं प्रकाश्य बुद्धौ प्रयच्छन्ति इति उक्तमासीत्। त्रिषु अपि बाह्यकरणापेक्षया अंतःकरणं प्रधानम्। अंतःकरणत्रितये अपि बुद्धिः प्रधाना भवति। यतः बाह्यानि करणानि आलोचनं कुर्वन्ति, आलोचनात् परं तत्र सम्मुग्ध विषयस्य सम्मुग्ध वस्तुनः संकल्पात्मकं ज्ञानं जायते, तन्नाम इदमित्थम् इति ज्ञानं जायते। ततः परं अभिमानः भवति, ततः परम अध्यवसायः नाम इदं मया कर्तव्यमिति कर्तव्यविनिर्णयो भवति। कर्तव्यविनिर्णयानुसारमेव पुनः कर्मेन्द्रियाणां प्रवृत्तिः, अपि च कर्तव्यविनिर्णय द्वारा एव वस्तुतः यः पुरुषस्य भोगः सोऽपि संभवति। तस्मात् बुद्धिरेव एतेषु त्रिषु अंतःकरणे ये अंतःकरणे त्रिविधं वर्तते तन्मध्ये अपि बुद्धिरेव प्रधाना भवति। इदानीं 37 कारिकायां इतोपि बुद्धेः प्राधान्यस्य ख्यापनार्थं विषयः उक्तः। सर्वविधम् उपभोगं प्रति बुद्धिरेव कारणं, सर्वं प्रत्युपभोगं यस्मात् पुरुषस्य साधयति बुद्धि। यतः बुद्धिः पुरुष संस्पर्शाद आपन्न चैतन्या वस्तुतः सुख दुःखादीनां यः उपभोगः स वस्तुतः बुद्धौ संभवति। पुरुषस्य तु तत्र अपरिणामित्वात् नित्यशुद्ध बुद्ध मुक्त स्वभावात् सुख दुःखादि स्पर्श एव वस्तुतः न भवति। सर्वोपि उपभोगः पुरुषस्यैव बुद्ध्या एव भवति। बुद्धेः संस्पर्शवशात् पुरुषे
बुद्धिगत सुख दुःखादीनां प्रतिफलनं प्रतिबिंबः भवति प्रतिबिंबं भवति इति कृत्वा वस्तुतः बुद्धिरेव पुरुषस्य भोगापवर्गादि साधने मुख्यः उपायः। अपि च प्रकृति पुरुषयोः यद् अंतरं यः भेदः तं भेदमपि वस्तुतः पुरुष एव ज्ञापयति बुद्धिरेव पुरुषाय ज्ञापयति। इदानीम् अत्रैव विचारः आगतः आसीत्। पुरुषः यदि प्रकृति पुरुष विज्ञान द्वारा अथवा भेद ज्ञान द्वारा मोक्षं जनयति तर्हि जन्यः मोक्षः अनित्य स्यात्। तस्य जन्यस्य मोक्षस्य अनित्यत्वं चेत पुनः आत्यन्तिकी दुःख निवृत्तिः कैवल्यं न संभवति। तस्मात् तत्र उक्तम् एवं नास्ति। पुरुष प्रकृति पुरुषयोः यद् अन्तरं तद् अत्यन्त सूक्ष्ममस्ति। यः भेदः सः अतीव सूक्ष्म भेदः। अत्यंत सूक्ष्म भेदवशात् सः भेदः कदाचित् न ज्ञायते। पुरुषः बुद्धिः तं भेदं सूक्ष्मम् अत्यंत दुर्ज्ञेयम् अपि पुरुषाय निवेदयति इति कारणेन तस्य एवं विध व्यवहारः। वस्तुतः मोक्षः जन्यः नास्ति अथवा भेदं पुरुषः करोति इति नास्ति, बुद्धिः करोति इति नास्ति। भेदस्तु वर्तते एव। तस्मात् तस्य यद् एवम् उक्तम् मोक्षः जन्यः तर्हि पुनः नश्यति एतत् न साधु। अत्र माठरवृत्तिकारः सम्यक् दृष्टान्तैः व्याख्याति। सः वदति त्रिषु अपि कालेषु देव तिर्यक मनुष्यादि योनिषु यः यः भोगः भवति ससभोगः वस्तुतः बुद्धिरेव निष्पादयति। कथम् इत्युक्ते यथा अमात्यः अमात्यः किं करोति? यावन्तः भृत्याः सन्ति कर्मकराः राजकर्मचारिणः सन्ति, कश्चित् अर्थविभागीयः वर्तते, कश्चित् चरः वर्तते, गूढ़चरः वर्तते, कश्चित् पुनः वाणिज्याध्यक्षः वर्तते। सर्वेषां वृत्तमादाय सः अमात्यः नृपाय निवेदयति। तथा बुद्धिः यावत्पर्यन्तं पुरुषस्य मया इदं भुक्तमिति उपभोगः उपलब्धिर्न जायते तावत्पर्यन्तं बुद्धिरेव पुरुषाय तत्सर्वं प्रदर्शयति।
इदानीम् अमात्यः यद् यत् करोति तत्सर्वम् आत्मनः कृते नैव करोति, सोऽपि राज्ञः कृते एव करोति, नृपाय एव निवेदयितुं करोति। तथैव बुद्धिरपि यद्यत् करोति पुरुषस्य कृते एव करोति। अतः वदति पुरुषस्य साधयति, सर्वं प्रति उपभोगं पुरुषस्य साधयति बुद्धिः। अत्र मठरवृत्तिकारः कथं दृष्टान्तं यच्छति इत्युक्ते, काचित् स्वैरिणी वर्तते, तन्नाम तस्याः पतिः नास्ति कोऽपि, किन्तु केनचित् पुरुषेण सह स वसति। स्वैरिणी अस्ति इति कृत्वा कदाचित् अन्योऽपि पुरुषः आगच्छेत्, तत्र समस्या नास्ति। इदानीं सा स्वैरिणी किन्तु अत्यन्तं धनवती अस्ति, प्रभूतं धनं तस्याः वर्तते। तस्याः गृहे ये भृत्याः अथवा कर्मकराः सन्ति, किंकराः सन्ति, किंकर्यः सन्ति, पाकादिकार्यं सर्वं कुर्वन्ति, ते पाकादिकार्यं यत् कुर्वन्ति तत् स्वैरिण्याः तद् गृहस्य या स्वामिनी स्वैरिणी वर्तते तस्याः आदेशेन कुर्वन्ति, किन्तु अन्ततो गत्वा तैः कृतस्य भोगः केन क्रियते? यः कामी पुरुषः स्वैरिण्याः गृहे तिष्ठति, स तु भोक्ता भवति। तद्वत् बुद्धिरपि बाह्यैः करणैः मनोहंकारादिभिश्च विषयाणां ग्रहणेन पुरुषस्य भोगं संपादयति स्वैरिणीवत्। कियत्पर्यन्तम् अयं कामुकः एतत् सर्वं भुङ्क्ते, नाम वृत्तिकारस्यापि एतादृश दृष्टान्तदाने किं प्रयोजनं? नाम एवं दृष्टान्त एव कुतः दत्तः? अन्यविधाः बहवः दृष्टान्ताः जगति सन्ति खलु। दृष्टान्तदानस्य प्रयोजनं नाम दृष्टान्तदानस्य किञ्चित् स्वारस्यमस्ति। कियत्पर्यन्तम् अयं कामुकः पुरुषः एवं स्वैरिण्याः गृहे विद्यमानानां किंकराणां सेवां प्राप्नुवन्ति अथवा तैः किंकरैः संपादितान् भोगान् भुङ्क्ते, यावत्पर्यन्तम् अयं कामुकः कामेन मोहितः अस्ति तावत्पर्यन्तमेव। यदा तस्य अयं मोहः अपगच्छति तदा तु स स्वयमेव स्वैरिणी गृहं परित्यज्य गच्छति, ततः परं भोगः नास्ति। एवमेव यावत्पर्यन्तं पुरुषः प्राकृत पदार्थेषु अहं मम इत्यभिमानवशात् मूढः वर्तते, तावत्पर्यन्तं बुद्धिः तस्य पुरुषस्य भोगाय यतते। यदा तु अयं केनचित् प्रकारेण शास्त्रोपदेशादीनां स्मरणेन वा कस्यचित्
सद्गुरोः उपदेशेन वा आत्मनः स्वरूपम् अनुभवति। हाँ, मया स्वैरिणी गृहे एवं वासः न कर्तव्यः, एतद् अधर्मजनकम्, इतः मया गन्तव्यम् इत्यादिकम् अनुभूय यदा सः तद्गृहं त्यजति तदा सोऽपि केवलः भवति। तद्वदत्रापि पुरुषः शास्त्राद्युपदेशवशात् यदा अहं प्राकृतः न प्रकृतितः प्राकृत पदार्थेभ्यश्च अत्यन्तं भिन्नः इति अवगच्छति, तदा अयमपि मुक्तः भवति। किन्तु तत्रापि वस्तुतः पुरुषस्य अहं प्रकृत्यादिभ्यो भिन्नः इति या उपलब्धि यः अनुभवः, तत्रापि वस्तुतः बुद्धेः कार्यमस्ति। तत् तत्र उक्तं सैव च विशिनष्टि ततः प्रधान पुरुषान्तरं सूक्ष्मम्। एवं किमर्थम् उच्यते इत्युक्ते अन्ततो गत्वा एतादृशस्य निःश्रेयसस्य अथवा प्रधान पुरुष विशेष विज्ञानस्य व्यक्ताव्यक्तज्ञ विज्ञानस्य अथवा सत्व पुरुषान्यता ख्यातिः इति यदुच्यते प्रधान पुरुष भेद ज्ञानस्य एवं झटिति एव उत्पद्यते इति तु नास्ति। कथं भवति तत्? तस्यापि कश्चित् प्रकारः तु वर्तते। कः सः प्रकारः? यदा अस्य पुरुषस्य सुकृतं जायते, धर्ममेषः सम्पादयति, धर्म बलात् ज्ञानं वैराग्यम् ऐश्वर्यं सम्पादयति, तदा एव एतादृश प्रकृति पुरुषान्यता सत्व पुरुषान्यता ख्यातिः तस्याः जायते, तस्य पुरुषस्य भवति। इदानीं धर्मः ज्ञानं विरागः ऐश्वर्यम् इति यदुक्तं, यत् अस्य सत्व पुरुषान्यता ख्याति रूपस्य विवेक ज्ञानस्य साधनं तदपि बुद्धिकृतमेव, बुद्धेरेव धर्मः इति कृत्वा अत्र उक्तं बुद्धिरेव अत्यंत सूक्ष्मं दुर्लक्ष्यं दुर्ज्ञेयम् पुरुषस्य पुरस्तादुपस्थापयति। यतः धर्म ज्ञान विराग ऐश्वर्यादिकं विशेषतः वैराग्यं विना, धर्म वैराग्यं विना, ज्ञानं विना एतत्तु नैव सम्भवति। अतः बुद्धिरेव भोगे अपि अपवर्गे अपि पुरुषस्य प्रधानं साधनम् इति कृत्वा बुद्धिरेव एतेषु त्रयोदश करणेषु अत्यन्तं प्रधाना वर्तते। एतावता करणानां स्वरूपाणि, तेषाम् उत्पत्ति प्रक्रिया, महत्तत्वात् अहंकारतत्त्वम्, अहंकारतत्त्वात् कथं वैकृतादि इन्द्रियाणि जायन्ते इत्यादि, तेषाम् असाधारण व्यापाराः,
स्वालक्षण्यं वृत्तिः इत्यनेन तेषां व्यापारद्वारा लक्षणं, सामान्यलक्षणं अंतःकरणानां त्रयाणां, बाह्यकरणानाम् अपि दशानां, विशेषलक्षणानि प्रत्येकम् इन्द्रियस्य व्यापाराः, सामान्यव्यापाराः आलोचनं, विशेषव्यापाराः, इन्द्रियैः शरीरस्य धारणं पंचवायुद्वारा, एवं इंद्रिय विषयक अथवा करण विषयक इति वक्तव्यं। करण विषयकः सर्वोऽपि विचारः एतावता अवसितः। तत्रापि तेषां क्रमिकत्वं, तेषां यौगपद्यम् अथवा अयौगपद्यम्, अपि च तत्र इदानीमेव यदुक्तं तत्र प्राधान्य अप्राधान्य विचारः, गुणप्रधान भाव विचारः, एतत् सर्वम् अवसितम् इदानीं भूतादेः तामसाद् अहंकारात् तन्मात्राणि जातानि, तेभ्यः भूतानाम् उत्पत्तिर्जाता, एवञ्च इंद्रियैः इतः पूर्वमेव विचारितमासीत्, उक्तमासीत् इंद्रियाणि विशेषाविशेष विषयाणि, एवं एतानि एते विशेषाविशेष विषयाः के विशेषाः के अविशेषाः तदस्माभिः सामान्यतः तत्र व्याख्यानकाले उक्तम्। इदानीं कारिकाकारस्य तु तादृशं वचनं न ज्ञातमासीत्। इदानीं कारिकाकारः विशेषान् अविशेषान् च निरूपयति। तन्मात्राणि अविशेषाः, तन्मात्राण्यविशेषास्तेभ्यो भूतानि पंच पंचभ्यः, एते स्मृता विशेषा शांता घोरा मूढ़ाः च। अत्यन्तं स्पष्टः अर्थः अस्ति कारिकायाः। तन्मात्राणि अविशेषाः, अविशेष विषयाः इत्युक्ते तन्मात्र रूपाः, तेभ्यः पंचभ्यः पंचभूतानि जायन्ते इति अध्याहार्यम्। तानि यानि पंचभूतानि इति उच्यते ते एव विशेषाः। कथं? शान्ताः घोराः मूढाः च। शब्दस्पर्श रूपरस गंध तन्मात्राणि एतेषु सत्वभागः उत्कटः भवति। रजस्तमसि रजस्तमसोः किंचित् अभिभवः अस्ति। अतः उदाहरणं तत्र उच्यते ग्रावादिस्थितः अग्निः। ग्रावा इत्युक्ते प्रस्तरः। यथा प्रस्तरे अग्निः अस्ति किन्तु अप्रकटः, प्रस्तरस्य बहु घर्षणादिकं क्रियते चेत् ततः अग्निः प्रकटितो भवति। तद्रूपेण तन्मात्रेषु अपि सत्वमेव प्रकटं, रजस्तमसोः प्रकटता नास्ति, अभिभूते स्तः। तेन एते विषयाः केवल सुख लक्षणाः, देवादीनामेव भोगयोग्याः भवन्ति। एतेषां शांत घोर मूढ़ इति भेदाः न भवन्ति। शांत घोर मूढ़ो भेदो नाम यत्र सत्वमुत्कटं तत् शान्तमिति उच्यते, यतः तत् सुखकरं। यत्र रजः उत्कटं तद् घोरमिति उच्यते, तद् दुःखकरं। यत्र मोहः उत्कटः तत्र मूढ़ इति उच्यते, यतः तत् मोहजनकमस्ति। तमः उत्कटं तत् मूढ़म् इति उच्यते। एतेभ्यः पंचभ्यः तन्मात्रेभ्यः पंचभूतानि भवन्ति। तानि पंचभूतानि
शांत घोर मूढ़ भेदेन त्रिधानी ते एव विशेषाः इत्युच्यन्ते। कथमुत्पत्तिः? अत्रापि किञ्चित् पञ्चीकरणवत् प्रक्रिया अस्ति। एकस्मादेव शब्दतन्मात्राद् आकाशम् उत्पद्यते, शब्दसहित स्पर्शतन्मात्राद् वायुरुत्पद्यते, शब्दस्पर्श सहित रूपतन्मात्राद् अग्निरुत्पद्यते। तत्र क्रमः यथा उपनिषदुक्तो वर्तते, आकाशाद् वायुः, वायोरग्निः, अग्नेरापः, अद्भ्यः पृथिवी, तेनैव क्रमेण सम्मिश्र तन्मात्रेभ्यः पंचभूतानि जायन्ते। तेषामपि पंचानां भूतानां वस्तुतः अन्यत्र शास्त्रादिषु यद्यपि साक्षादत्र सांख्यशास्त्रे कुत्रापि स्थूल सूक्ष्म विचारः न कृतः भूतेषु, किन्तु स्थूल सूक्ष्म भेदः अपि उच्यते। स्थूल सूक्ष्म भेदः नाम इदानीं शब्दतन्मात्राद् उत्पन्नं यद् आकाशं तत्तु सूक्ष्मम् आकाशम्, शब्द सहित स्पर्श तन्मात्राद् उत्पन्नो वायुः सूक्ष्म वायुः। एवं पंचभूतानां उत्पत्तेः परम् एतेषां पंचभूतानां पुनः पंचीकरणं भवति। पंचीकरण प्रक्रिया वेदान्तादिषु प्रसिद्धा एव अस्ति। अर्धः भागः आकाशस्य, अपरः यः अर्धभागः अस्ति तत्र अन्येषां चतुर्णामपि सूक्ष्मभूतानां समानतया मिश्रणं यद् भवति तत् पंचीकरणम् इति उच्यते। तदेव स्थूलं, तदेव अस्माभिः गृह्यते, इन्द्रियैः गृह्यते। एतानि यानि पंचभूतानि अस्माभिः गृह्यन्ते तानि शांत घोर मूढ़ भेदेन त्रिविधानि भवन्ति। इत्युक्ते तत्र सुख तस्य समानस्य एव आकाशस्य सुखजनकता अपि वर्तते, दुःखजनकता अपि वर्तते। समानस्य वायोः सुखजनकता, दुःखजनकता। तन्मात्राणि अविशेषाः इत्युच्यन्ते। कुतः? यतः तेषु तन्मात्रेषु इदं शब्दतन्मात्रम्, इदं रूपतन्मात्रम्, इदं रसतन्मात्रम् इति पृथक् पृथक् विशिष्य ग्रहणम् अस्मदादिभिः कर्तुं न शक्यते। अस्माकम् इन्द्रियस्य तादृश सामर्थ्यमेव नास्ति इति कारणेन। अतः तानि अविशेषाः इति उच्यन्ते। विशिष्य ग्रहणं न भवति। एतेषां तु पंचभूतानां विशिष्य ग्रहणं भवति इति कारणेन तेषां विशेषः इति व्यवहारः। एवञ्च एतानि पंचभूतानि विशेषरूपाणि तेषां प्रत्येकं शांत घोर मूढ़ भेदेन त्रिविधम्। अत्र माठरवृत्तिकारः पुनः अस्मिन् भागे माठरवृत्तिकारस्य अत्यन्तं रमणीया व्याख्या वर्तते। कथं पंच भूतानां शान्तत्वं गूढत्वं घोरत्वं च इत्यत्र दृष्टान्तमुखेन वदति सः। इदानीं कश्चन अत्यन्तं लघुनि गृहे वसति। दीर्घकालं सः तस्मिन् लघुनि एकस्मिन्, यथा इदानीं कारावासे कश्चित् स्थापितः चेत् सॉलिटरी सेल इति भवति। तत्र तेन अत्यन्तं लघुनि गृहे एकेन वासः कर्तव्यः दीर्घकालं यावत्।
सः दीर्घकालं तस्मिन् एकस्मिन् लघुनि प्रकोष्ठे निवसति। कदाचित् यदि सः अवकाशं प्राप्नोति, बहिरागच्छति, तदा आकाशं दृष्ट्वा तस्य सुखं जायते। तत् आकाशं तस्य सुखकरं, तत्र आकाशं शान्तम्। इदानीं कश्चित् जनः यस्य गृहं नास्ति, आकाशे आकाशस्य अधः एव यस्य वासः, तस्य कृते तु आकाशं दुःखकरं, यतः शीतेन वृष्ट्या घर्मेण पीडितो भवति। एवमेव कश्चित् पान्थः, पथिकः कुत्रचित् महती प्रान्तरे गमनकाले पतितः। बहु बृहत् क्षेत्रमस्ति, परितः यत्र कुत्रापि पश्यति चेत् कुत्रापि ग्रामस्य चिह्नं न दृश्यते। भीतः भवति। दिक् निर्धारणं न शक्यं तेन। इदानीं महत् क्षेत्रमस्ति, महत् प्रान्तरमस्ति, कुत्र गन्तव्यम्? यत्र पश्यति सर्वत्र आकाशमेव। तस्य कृते आकाशं तु मोहजनकमस्ति। कर्तव्यनिर्णयं कर्तुं न समर्थो भवति सः, यतः सर्वत्र तस्य आकाशः। तस्य तु आकाशः मूढः। एवं आकाशस्य शान्तघोरमूढभेदाः कल्पयितुं शक्यन्ते। एवमेव वायुः अपि। ग्रीष्मकाले वातायनद्वारेण मन्दः वायुः प्रवहति चेत् शीतलः वायुः सुखकरः भवति। तदेव इदानीं शैत्यकाले प्रवहन् वायुः दुःखकरः भवति। अथवा अत्र तु एवम् उच्यते, शीतकाले यः वायुः प्रवहति सः दुःखकरोऽपि नास्ति, मोहजनकः एव अस्ति। केवलं कम्बलेन आच्छाद्य शयनम् एव कुर्मः इत्येव मनः, अतः तत्र मोहजनकमेव अस्ति। दुःखजनकता तु वायोः, इदानीं यदि झञ्झादिरूपेण वायुः प्रवहति, तदा प्रबल झञ्झा अस्ति, तर्हि वायुः दुःखजनकः भवति। एवं घोरः वायुः। जलस्यापि तथा। अग्निः, वायोः परम् अग्निः। शीतार्तस्य सुखजनकः, ग्रीष्मार्तस्य दुःखजनकः। यदि कुत्रचित् अग्निकाण्डं जायते, दुर्घटनया अग्निः कुत्रचित् ज्वलितः अस्ति ग्रामे नगरे, तर्हि सः अग्निः मोहजनकः भवति। यस्य अनुभवः अस्ति स एव जानाति क्व गन्तव्यं, किं कर्तव्यम् इति। कर्तव्यनिर्णयः एव न शक्यः, तदेव मोहः भवति। जलस्यापि तथा। ग्रीष्मकाले तृष्णार्तस्य जलं शान्तम्, अस्मिन् काले शीतलं जलं, यः स्नाति तस्य घोरम्। तदेव जलं, यदि कश्चित् नाविकः अथवा कश्चित् पुरुषः यः अगाध समुद्रे पतितः अस्ति, नौकां चालयन् कथंचित् गतः, परितः कुत्रापि स्थलभागः न दृश्यते, तस्य मोहं जनयति, मूढः
पृथिव्याः विषयेपि एवम्। अत्यन्तं ग्रीष्मकाले सिकता बालुका भवति चेत् घोररूपा, वर्षादिकालेषु यदा सुन्दरं तत्र ग्रामे सस्यानि प्रवृद्धानि सन्ति तदा तु सुखकरमस्ति, कदाचित् मोहजनकं भवति। एवं एतेषां पञ्चानामपि भूतानां शान्तता अस्ति, मूढता अस्ति, घोरत्वमपि अस्ति। देवानां तु ऊर्ध्वस्रोतसां तु ये तत्र विशिष्ट पूर्व संचित कर्मादिवशात् भोगमात्रम् आनंद सुख भोगमात्रं कुर्वन्ति तेषां तु तन्मात्र तन्मात्राणि एव भोग्यानि, तानि तु पंच विषयाः तत्रापि सन्ति शब्दादयः, किन्तु तत्र किमस्ति, केवलं सुखमयमेव अस्ति, स्वभावतः एव तत्र सुखमेव अस्ति, दुःखादिकं नास्ति। उदाहरणार्थम् इदानीं शर्करा वर्तते, स्वभावतः मिष्टमेव मधुरमेव, निम्बं स्वभावतः तिक्तमेव, एवं पंच तन्मात्राणि यानि सन्ति तानि स्वभावतः सुखमयानि एव भवन्ति। अतः तत्र निर्विशेषाः, अत्र तु विशेषाः सन्ति। आकाशं कदाचित् शान्तं, कदाचित् घोरं, कदाचित् मूढं, तत्र एवं नास्ति, तत्र सर्वदा शान्तमेव, विशेष एव नास्ति। तन्मात्रादि विषयेषु सर्वदा शान्तता एव, सुखमयमेव, अतः अविषयत्वम् अविशेषः निर्विशेषः इति तदुच्यते। एतावदुक्तं चेदपि वस्तुतः सर्वं तत्त्वं व्याख्यातं वा इत्युक्ते न व्याख्यातं, यतः एतावत्पर्यन्तं यद्यद् व्याख्यातं तत् सर्वं भोग्यमेव व्याख्यातम्। अस्माकं यत् स्वरूपम् अस्ति, अस्माकं स्वरूपं नाम आत्मत्वेन यत् स्वरूपं न अनुभूयमानं यत् स्वरूपं, शरीरं यद् वर्तते अस्माकं, यत्र अहमभिमानः सर्वापेक्षया अधिकः, तस्यैव विस्तारः नास्ति। पंचभूतानि उक्तानि, पंचभूतानां शान्तत्व घोरत्व मूढत्वादिकम् उक्तं, किन्तु पंचभूतानां ततः परं यः परिणामः शरीर रूपेण तदिदानीं व्याख्याते। सूक्ष्म अस्य इतः पूर्वं ये यानि पंचभूतानि उक्तानि तेषां पंचभूतानां पुनः त्रिधा भेदः। सूक्ष्मः इत्येकः भेदः, माता पितृजः इति द्वितीयो भेदः, महाभूतम् इति तृतीयो भेदः। तत्र कारिकायां वदति सूक्ष्मा माता पितृजा प्रभूतैः सह त्रिधा विशेषाः। विशेषाः इत्युक्ते इतः पूर्वं ये विशेष विषयाः इत्युक्तं, भूतस्य त्रिधा भेदः। प्रभूतैः सह सूक्ष्माः माता पितृजाश्च इत्युक्ते सूक्ष्मः इति एकः भेदः, माता पितृजः इति अपरः भेदः, प्रभूतः इति अपरो भेदः। प्रभूत इत्युक्ते प्रकृष्टं भूतं प्रभूतम् इत्युच्यते।
प्रकृष्टम नाम महत्वम महाभूतम इति तृतीयो भेदः। एतेषु त्रिषु भेदेषु यः सूक्ष्मः इति तत् नित्यं नित्यं कथं भवति? इदानीमेव पूर्वमुक्तम् अहङ्कारात् उत्पन्नं तन्मात्रं तन्मात्रात् उत्पन्नं भूतमिति उक्तं, तत् पुनः नित्यमिति कथम् उच्यते? एतत् नित्यता नाम का इति अयं प्रश्नः अत्र वर्तते। सूक्ष्माः तेषां नियताः इति उच्यते। नियतः नाम नित्यः एव। मातापितृजाः निवर्तन्ते, मातापितृजाः ये विशेषाः ते नश्यन्ति। एतस्य किं रहस्यम्? एवमस्ति, तत्र एवम् उच्यते। एतदस्माभिः पूर्वमपि कदाचित् आलोचितमासीत्। एभिः पञ्चभिः भूतैः त्रीणि वस्तूनि सम्पाद्यन्ते। प्रथमं वस्तु तावत् सूक्ष्म शरीरम्। एतत् पूर्वम् आलोचितमासीत्। सूक्ष्म शरीरस्य त्रयोदशाङ्गानि इत्यादि उक्तम्। त्रयोदशकरणमेव। तत् सूक्ष्म शरीरम् इति उच्यते। तत् नित्यम् इति कथम् उच्यते? अत्र नित्यत्वं नाम आदि सृष्टिकाले यदा सृष्टिः जायते तस्मिन् काले एते उत्पद्यन्ते, नाम एतानि सूक्ष्म शरीराणि। तत्र त्रयोदश करणस्य समुदायः। तदेव नियततया तिष्ठति यावत् कल्पान्तम्। कल्पांत कालम यावत् तेषां स्थितिः। अतएव तस्य नित्यत्वम् इति उच्यते। सृष्टेः प्रथमक्षणे जायते, कल्पांत कालं तिष्ठति इति कृत्वा नित्यम् इति उच्यते। माता पितृजाः इत्यस्य कः अर्थः इत्युक्ते मातुः पितुश्च जायते स्थूलं यत् शरीरम्। एतत् षाट्कौशिकं शरीरमिति उच्यते। षाट्कौशिकं नाम षड्विध कोशैः जातं। तत्र एवम् अस्माकं विचारः वर्तते, सांख्यानाम् अथवा पुराणादिषु अपि एतदुच्यते। षड्भिः कोशैः शरीरं निर्मितं भवति। षड्भिः इति अनुक्त्वा षड्विधैः इति वक्तव्यम्। षड्विध कोशैः शरीरस्य स्थूल शरीरस्य उत्पत्तिः निर्माणम्। एतेषु त्रिविध कोशाः मातुः आगच्छन्ति, त्रिविध कोशाः पितुः आगच्छन्ति। मातुः रजो द्वारा, पितुः शुक्र द्वारा। किं किम् आगच्छति? मातुः आगच्छन्ति रक्तं, मांसं, रसः। पितुः आगच्छन्ति स्नायुः, अस्थि, मज्जा। एभिः षड्भिरेव शरीरम् उत्पद्यते। एषा प्रक्रिया अन्यत्रापि वेदान्तादिषु अपि एवमेव स्वीक्रियते। तत्र एवं वदन्ति, यदा जीवस्य स्वर्ग नरकादिषु यः भोगः अस्ति
स भोगः समाप्यते ततः परं ते सोमादि मार्गेण पुनः पृथिवीम् आगच्छन्ति। सोमादि मार्गेण पृथिव्याम् आगमनं नाम तदा सः जीवः, जीवः इत्युक्ते सूक्ष्म शरीरोपहित पुरुषः। तत् सूक्ष्म शरीरमेव वस्तुतः अत्र पुरुष शब्देनापि उच्यते। सोममण्डले किंचित स्थितं ततः परं वृष्टि द्वारा भूमिम् अवतरति, सस्यं प्रविशति भूमितः, तत् मात्रा पित्रा च भुक्तं, ततः परं पुनः गर्भात् तस्य शरीर स्थूल शरीरेण निर्गमनम् इत्येवं प्रक्रिया। तत् उपनिषदादिषु अपि एवं किञ्चित् वर्णितमस्ति। तस्य विस्तरेण अत्र उपस्थापनम् अप्रासंगिकं भवति। माता पितृजं यत् स्थूलं शरीरमस्ति तत् स्थूलं शरीरं प्रविशति सूक्ष्म शरीरोपहितं यत् चैतन्यं पुरुषः अथवा सूक्ष्म शरीरम् इत्येव स्वीक्रियताम्। सूक्ष्म शरीरं तत् स्थूल शरीरं प्रविश्य एव जन्म लभते। अतः तत् निवर्तते इत्युच्यते। निवर्तते नाम तन्नश्यति, किंतु यत् कर्म फलादिकम् आरब्धम अथवा प्रारब्धम इति उच्यते तत्सर्वं सूक्ष्म शरीरे एव संचितं भवति वासना रूपेण। अतः तत् फलं पुनः तत् सूक्ष्म शरीर द्वारा नवीन स्थूल शरीरे यदा प्रविशति तत्र तत् फलानुसारेण तस्य शरीरिणः प्रवृत्तयः जायन्ते। एतत्तु मृत्युकाले सूक्ष्म माता पितृजं यत् शरीरमस्ति पांचभौतिकं तत् निवर्तते, तत् नश्यति। सूक्ष्म शरीरस्य तु नियतत्वात् संसरणं भवति। एकस्माद् अपरम् अपरस्माद् अपरम् इत्येवं कृत्वा भिन्न भिन्न योनिषु भिन्न भिन्न शरीरेषु तत् कथं तस्य संसरणम् अथवा तत्र सूक्ष्म शरीरं कीदृशम् अस्ति इति तद् विषये इदानीम् उच्यते। एतत् पूर्वमपि अस्याः कारिकायाः उल्लेखः कृतः आसीत्। यदा तस्मात् तत्संयोगात् अचेतनं चेतनावदिव लिंगम् इति उक्तमासीत्। तत्र लिंगशब्देन किं ग्राह्यम् इति प्रसंगे ४० कारिकायां तस्य वर्णनादिकम् अस्ति इति तत्काले उक्तमासीत्। इदानीम् अत्र उच्यते पूर्वोत्पन्नम् असक्तं नियतं महदादि सूक्ष्म पर्यन्तं संसरति निरुपभोगं भावैरधिवासितं लिंगम इति। सर्गादौ एव पंच तन्मात्राणि त्रयोदश करणानि च उत्पद्यन्ते पूर्वोत्पन्नम् इति उच्यते। असक्तम् इत्युक्ते कुत्रापि स्थूल शरीरे असंयुक्तम् अपि च अत्यंत सूक्ष्मं येन क्वचित् शिलायामपि प्रवेष्टुं शक्नोति, महति गजादि शरीरेपि प्रवेष्टुं शक्नोति। कुत्रापि तस्य बाधा नास्ति। असक्तम् इत्यस्य वाचस्पतिमिश्रपादाः व्याख्यानं कुर्वन्ति अव्याहतं, यस्य व्याहतिः न शक्या, कुत्रापि तस्य निरोधः न शक्यः, यत्र कुत्रापि प्रवेष्टुं शक्नोति, तादृशम्।
नियतम सृष्टेः प्रारंभात् महाप्रलयं यावत् स्थायी। किम तत् महदादि सूक्ष्म पर्यन्तम इत्युक्ते महत्तत्वम अहंकारतत्वम बुद्धितत्वम मनः महत्तत्वम अहंकारतत्वम मनः दश इंद्रियाणि पंचतन्मात्राणि सूक्ष्म भूतानि इतः पूर्वम् उक्तं खलु पंचभूतानामपि त्रिधा भेदः कृतः सूक्ष्मं माता पितृजं महाभूतमिति तत्र सूक्ष्म भूतानि यानि सन्ति तानि प्रलय कालम सृष्टेः आरंभात् तिष्ठन्ति। अतः एतानि अष्टादश प्लस सूक्ष्म भूतानि इति त्रयोविंशतिः प्रलय काल पर्यन्तं तिष्ठन्ति। तानि पुनः संसरति इति उच्यते। तेषामेव एकैकं षट्कौशिकं शरीरं गृह्णाति त्यजति गृह्णाति त्यजति एतदेव संसरणम् इति उच्यते। संसरति निरुपभोगम् इति वदति। यस्य उपभोगः नास्ति स्थूल शरीरस्य तत् निरुपभोगम् तादृशं निरुपभोगं षट्कौशिकं स्थूल शरीरं संसरति एकं प्रविशति एकं जहाति एकं प्रविशति एकं त्यजति एवं। अपि च भावैः अधिवासितम् धर्म ज्ञान विराग ऐश्वर्याणि अधर्म अज्ञान अवैराग्य अनैश्वर्याणि एतेषां भावः इति व्यवहारः इति वाचस्पति मिश्राः कथयन्ति। एतानि सूक्ष्मभूतानि अपि च महदादिकमपि धर्मादि द्वारा अधिवासितं भवति उपरञ्जितं भवति। कथं? यथा वस्त्रे किंचित् विलेपनं स्थापितम् इदानीं वस्त्रं सुरभि नास्ति वस्त्रस्य सौरभं नास्ति किन्तु विलेपनं यत् स्थापितं तद्बलात् वस्त्रमपि सुरभि जातं तद्वत् तदेव उपरञ्जनम्। तद्वदेव धर्माधर्मादिभिः भावैः अस्य सूक्ष्म शरीरस्य उपरञ्जनं संभवति। तेन कदाचित् धर्माधर्मादि बलात् तस्य भिन्न भिन्न शरीरेषु प्रवेशः उत्कृष्ट धर्मादि बलात् तस्य देवयोनिषु अपि नाम देवादि शरीरे अपि तस्य सूक्ष्म शरीरस्य प्रवेशः भवितुमर्हति पश्वादि शरीरेपि प्रवेशः भवितुमर्हति। एतद् यदुक्तं तदेव लिंगम लिंग शब्देन एतेषामेव ग्रहणं कर्तव्यं। लिंगम इत्युक्ते किं? प्रलय काले लयं गच्छति इति लिंगम। प्रलय काले प्रधाने एतेषां लयो भवति अतः एतेषां
लिंगमिति व्यवहारः। लीनं लयं गच्छति इति लिंगम, लीनं भवति इति लिंगम। इदानीम् अयं प्रश्नः भवति, एवंविध सूक्ष्म शरीर कल्पना अनपेक्षिता, सूक्ष्मं शरीरं संचरति संसरति इत्यादि उच्यते खलु। त्रयोदश विधं करणमेव सूक्ष्म तत्र संसरति इति वक्तुं शक्यते। किमर्थं पुनः सूक्ष्म भूतद्वारा सूक्ष्म शरीरस्य कल्पना क्रियते? तत् सूक्ष्म शरीरमपि कीदृशं तत्र उक्तं, यथा बाह्य शरीरस्य शिरः पादः बाहुः उदरं पृष्ठं ग्रीवा पार्श्वादिकमस्ति, तद्वदेव सूक्ष्म शरीरस्यापि वर्तन्ते। केवलम् अत्यंत सूक्ष्म भूतद्वारा तत् निर्मितमिति कृत्वा तत् इन्द्रियगोचरं न भवति। किन्तु यथा स्थूल शरीरस्य अंगानि तथैव सूक्ष्म शरीरस्यापि अंगानि सन्ति। तेषाम् अंगानां कुतः तत्र तादृश सूक्ष्म शरीरस्य कल्पने किं तावत् प्रमाणं, किमर्थं तत् स्वीक्रियते? करणानि एव स्थूल शरीरं प्रविशन्ति ततः निर्गच्छन्ति इति स्वीक्रियताम्। अतः अग्रिमकारिकां वदति, चित्रं यथाश्रयं ऋते स्थान्वादिभ्यो विना यथा छाया, तद्वद् विना विशेषैर्न तिष्ठति निराश्रयं लिंगम्। चित्रं कुत्रचित् अंकितम्। इदानीं वस्त्रं किञ्चिदस्ति, पट्टं कैनवास इति वदति, तत्र अंकितम्, अथवा कुत्रचित् भित्तौ अंकितम्। इदानीं तद् वस्त्रम् अथवा सा भित्तिः यदि नश्यति तर्हि चित्रं तिष्ठति वा? न तिष्ठति। तद् वस्त्रम् अथवा भित्तिः तदेव चित्रस्य आश्रयः। एवञ्च आश्रयं ऋते चित्तं न तिष्ठति। छाया अस्ति, कस्य स्थाणुः, तस्य स्थाणोः छाया पतति। स्थाणुः अपसरति चेत्, नाम स्थाणोः यदि पातनं क्रियते, नाशः क्रियते, तर्हि छाया कथं स्यात्? एवमेव विशेषैः विना भूतैः विना करणानामपि स्थितिर्न भवितुमर्हति। करणानि अपि सूक्ष्मं शरीरम् अवलम्ब्य एव वर्तितुं शक्नुवन्ति। तस्मात् सूक्ष्म शरीरस्य आवश्यकता। एतादृशः सूक्ष्म शरीरः उपनिषदादिषु अपि श्रुतिस्मृत्योः पुरुष शब्देनापि उच्यते। तत्र उदाहरणम् उक्तं कठोपनिषदि, अंगुष्ठमात्र पुरुषः, तत्र त्वं स्वाच्छरीरात् प्रवृहेन मुञ्जादिवेशितां धैर्येण तं पुरुषम् आत्मनः शरीरात् प्रवृहेत्, आत्मनः शरीरात् पृथक् कुर्यात्। कथं पृथक् करणं? यथा मुञ्जात् ईशिका, मुञ्जम् इति कश्चित् तृणविशेषः, तस्मिन् तस्य तृणस्य मध्ये किंचित सूक्ष्म तृणं किंचित वर्तते, तद निष्कास्य तद्वारा रज्जुः क्रियते। एवं यथा मुञ्जं तत् तृणमेव, तस्यैव अंतर्वर्ती कश्चित् भागः भवति, तदीशिका इति उच्यते। तस्य यथा पृथक्करणं क्रियते तद्वत् स्वात् शरीरात् पुरुषस्य पृथक्करणम् आवश्यकम् इति श्रुतौ उच्यते। तत्र अयं यः पुरुषः इति उच्यते सूक्ष्म शरीरमेव। यथा स्थूले मुञ्जे सूक्ष्मा ईशिका भवति, तद्वत् स्थूले शरीरे सूक्ष्मं शरीरम्। इदानीं सामान्यतः यत्र
उपनिषदादिकमस्ति तत्र एतादृशः अर्थः न वर्णितः स्यात्, यतः तत्र तु साम्प्रदायिक भाष्यमनुसृत्य अर्थवर्णनं क्रियते खलु। तन्नाम अद्वैतपरकं व्याख्यानं स्यात् अथवा विशिष्टाद्वैतपरकं वा अद्वैतपरकं वा व्याख्यानं स्यात्, किन्तु सांख्याः एतस्य एवं विधं व्याख्यानं विदधति। इदानीं सांख्याचार्यैः स्वस्वटीकासु कुत्रचित् एतादृशं व्याख्यानम् उक्तं, किन्तु तद्रीत्या उपनिषद ग्रंथस्य तु अर्थः कुत्रापि न प्रकाशितः। अतः सामान्यतः प्रकाशितेषु ग्रंथेषु अयम् अर्थः न स्यात्। अयम् अर्थस्तु सांख्याचार्यैः स्वस्वटीकासु एव वर्णितम्। एवमेव महाभारते सावित्री उपाख्यानं यदस्ति, सावित्र्याः पतिः सत्यवान्, सत्यवतः मृत्युकालस्य वर्णना एवं क्रियते। ततः सत्यवतः कायात् पाशबद्धं वशंगतम् अंगुष्ठमात्रं पुरुषं निश्चकर्ष यमो बलात् इति। किमस्ति ततः सत्यवतः कायात्, सत्यवान् मृतः। इदानीं तस्य सत्यवतः यत् स्थूलं शरीरमस्ति, तस्मात् स्थूल शरीरात् यमः बलात् तस्य वशंगतं पुरुषं पाशबद्धं कृत्वा, अंगुष्ठमात्रं पुरुषं पाशबद्धं कृत्वा निश्चकर्ष, आकृष्टवान्। अयं यः अंगुष्ठमात्र पुरुषः इति उच्यते सः कः? नित्यशुद्ध बुद्धमुक्त स्वभावः पुरुषो वा? न। कुतः? तस्य बंधनं वा तस्य आकर्षणं वा न शक्यम्। द्विधा व्याख्यातव्यम्। एकं तु सः नित्यशुद्ध बुद्धमुक्त स्वभावः आत्मा, तस्य कथं बन्धनं स्यात्? तदपि पाशेन। तस्य बन्धनं नाम यद् उच्यते पुरुषस्य बन्धनम्, आत्मनः बन्धनम् इत्युक्ते प्रकृत्या सह तस्य एकात्म बोधः एव बन्धनम् इति उच्यते। वास्तविकं बन्धनं तु नास्ति, किन्तु अत्र तु यमः स्वपाशेन एनं बद्ध्वा नयति इति उच्यते। अपि च अयं जीवः अणुरूपः इति अन्यत्र अन्यत्र, यद्यपि नैयायिकाः कथयन्ति आत्मा तावत् विभुः महत् परिमाणं, किन्तु अन्यत्र सर्वत्रापि प्रायः दर्शनेषु अयं यः जीवः आत्मा, जीवात्मा, सः अणुः, अत्यन्तं सूक्ष्म परिमाणवत्। अतः तस्य अत्यंत सूक्ष्मस्य बन्धनं न शक्यम्। किन्तु अत्र उच्यते बन्धनं कृत्वा, पाशबद्धं, पाशेन बद्ध्वा तम आकृष्य नयति इति वदति यमः। एतत् कथम् इत्युक्ते अत्र यः अंगुष्ठमात्र पुरुषः इति यः उच्यते सः सूक्ष्म शरीर रूपः। तदा एव तस्य आकर्षणं, तस्य बन्धनादिकं संभविष्यति। अतः श्रुतिस्मृति प्रमाणादेव इदं सूक्ष्म शरीरं सिद्धम्। इदानीं अस्य सूक्ष्म शरीरस्य भिन्न भिन्न स्थूले शरीरे संसरणम् उक्तम्। संसरति, एकैकं देहं प्रविशति, तं देहं परित्यज्य अन्यमन्यं देहं गच्छति। अयं यः इदं यत् संसरणं तत् कथम्?
कुतः इदं संसरणं जायते। तत्र अग्रिम द्विचत्वारिंशत्तमी कारिका, द्विचत्वारिंशी कारिका तत्र उच्यते पुरुषार्थ हेतुकमिदं निमित्त नैमित्तिक प्रसंगेन प्रकृतेर्विभुत्व योगा नटवद् व्यवतिष्ठते लिंगम। भिन्न भिन्न शरीरेषु तस्य संसरणस्य हेतुः पुरुषार्थः। तत् पूर्वं विचारः कृतः आसीत् पुरुषस्य भोगः। कथं निमित्त नैमित्तिक प्रसंगेन। किंचित् निमित्तमस्ति किंचित् नैमित्तिकमस्ति। निमित्तं किं? धर्मः अधर्मः। तन्निमित्तवशात् नैमित्तिकानि शरीराणि जायन्ते। देव शरीरम, तिर्यक शरीरम, मनुष्य शरीरादिकम। प्रकृतेर विभुत्वात् विभुत्व योगात् नटवत् व्यवतिष्ठते यथा कश्चित् नटः। नाम इदानीं प्रकृतेर्विभुत्व योगः कः? तत्र प्रकृतेर्विभुत्व योगो नाम इदानीं तत् सूक्ष्म शरीरं निमित्तेनापि संयुक्तं भवति नैमित्तिकेनापि संयुक्तं भवति। कदाचित् देव शरीरे, कदाचित् पशु शरीरे, कदाचित् मनुष्यादि शरीरे। एतत् कथं संभवति? तद् प्रकृतेर्विभुत्व योगात् इति उच्यते। यथा कश्चित् नटः कुत्रचित् नाटके रामस्य, कुत्रचित् नाटके कृष्णस्य, कुत्रचित् नाटके कंसस्य अभिनयं करोति, तद्वत् एतत् सूक्ष्म शरीरं भिन्न भिन्न शरीरेषु प्रविष्टं भिन्नान् भिन्नान् भोगान् अनुभवति, पुरुषस्य उपभोगं जनयति। एवं अग्रे एते निमित्तानि कानि नैमित्तिकानि कानि तद्विषये तस्य कथं भेदादिकम् एतत् सर्वमपि अग्रे विचार्यते 43तमकारिकायां। तत् सोमवासरे तस्य पुनः आलोचनम् आरभ्यते। किञ्चित् निवेदनमस्ति। इदानीं अद्य रात्रौ भवतां कृते द्वितीय यद् असैन्मेण्ट् अस्ति तस्य प्रश्नाः गच्छन्ति। 6 प्रश्नाः भविष्यन्ति। तथैव यथा पूर्वं गणविभागः कृतः आसीत्, प्रथमगणेन 3 प्रश्नाः लेखनीयाः, द्वितीयगणेन अन्ये 3 प्रश्नाः लेखनीयाः इति अस्ति। तत्तु केन किं कः प्रश्नः लेखनीयः इत्यादि विषये निर्देशः तत्र यत् भवतां कृते फॉर्म दीयते तत्रैव लिखितं भविष्यति। अपि च 29 दिनाङ्कं यावत् प्रश्नानाम् उत्तराणि विलिख्य यथा पूर्वं भवद्भिः पूर्वस्य दत्तमासीत् तद्वदेव एतेषामपि यच्छन्तु। इदमेव अन्तिमम् असैन्मेण्ट् अस्ति। अद्य अत्रैव समाप्यते। कस्यापि किमपि जिज्ञास्यमस्ति चेत्, प्रश्नः पृच्छा वर्तते चेत् पृच्छन्तु। तर्हि अत्र समापयामः। ओम शान्ति शान्ति शान्तिः। हरिः ओम तत्सत्।
श्रीरामकृष्णार्पणमस्तु। स्थापकाय च धर्मस्य सर्वधर्मस्वरूपिणे अवतारवरिष्ठाय रामकृष्णाय ते नमः। रामकृष्णाय ते नमः।